नारायणीयं दशकं 10 ततो विमानादज विष्णुरुद्राः त्वद्गोपुरद्वार्यवरुह्य सद्यः स्त्रियः कृता देवि तवेच्छयैव सविस्मयास्त्वन्निकटं समीयुः कृतप्रणामास्तव पादयुग्मनखेषु विश्वं प्रतिबिम्बितं ते विलोक्य साश्चर्यममोघवाग्भिः पृथक् पृथक् तुष्टुरम्बिके त्वां नुतिप्रसन्ना निजसर्गशक्तिं महासरस्वत्यभिधामजाय रक्षार्धशक्तिं हरये महालक्ष्म्याख्यां च लीला निरते ददाध गौरीं महाकाल्यभिधां च दत्त्वा संहारशक्तिं गिरिशाय मातः नवाक्षरं मन्त्रमुदीरयन्ति बद्धाञ्जलिं स्तान् स्मितपूर्वमात ब्रह्मण्हरे रुद्रमदीयशक्ति त्रयेण दत्तेन सुखं भवन्तः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्तु मे शासनया विनीताः मान्या भवद्भिः खलु शक्तयो मे स्याशक्तिहीनं सकलं विनिन्द्यं स्मरेत मां सन्ततमेव मुक्त्वा प्रस्थापयामासि ततां स्त्रीमूर्तीन् नत्वा त्रयस्ते भवतीं निवृत्ताः पुंस्त्वं गता आरुरुहुर्विमानं सद्यस्थिरो दाससुधासमुद्रः द्वीपो विमानश्च तिरो बभूवुः एकार्णवे पङ्कजसन्निधौ च हतासुरे ते खलु तस्तिवांसः दृष्टं नु सत्यं किमु बुद्धिमोहः स्वप्नो नु किं वेति च न व्यजानन् ततस्त्रयस्ते खलु सत्यलोकवैकुण्ठकैलास कृतादिवासाः ब्रह्माण्डसृष्ट्यादिषु दत्तचित्ताः त्वां सर्वशक्ताम् अभजन्त देवी सुधासमुद्रं तरलोर्मिमालं स्थानं मणिद्वीपमनोपमं ते मञ्चे निषण्णां भवतीं च चित्ते पश्यानि ते देवि नमः प्रसीद त्वमेवाघवा वा धृता सत्यवादिन्य जाता जिता क्रोधनात् क्रोधनिष्ठा इडा पिङ्गळा त्वं सुषुम्ना च नाडी नमस्ते जगद्धारिणि त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।